अस्य श्रीरुद्राध्याय प्रश्न महामन्त्रस्य अघोर ऋषिः अनुष्टुप् छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता नमः शिवायेति बीजम् शिवतरायेति शक्तिः महादेवायेति कीलकम् श्री साम्ब सदाशिव प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानम् आपाताळनभस्थलान्त भुवन ब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतमेकमीशमनिशं रुद्रानुवाकान् जपेत् ध्यायेदीप्सितसिद्धये ध्रुवपदं विप्रो।